नमः श्री राम रक्षा स्तोत्र मंत्रस्य बुद्ध कौशिक ऋषि श्री रंता राम चंद्र देवता दुष्टुप चंदा श्री सीता सती श्रीमत् हनुमान कीलकम् श्रीराम चंद्र चतुर्थे संक्रमन्ति विनियोगाः ध्यानम् ध्याये ध्याजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् प्रीतम् वासे वसानम् नवकमलधर स्वर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीता मुखकमलविरल लोचनम् मीरदाभम् नानालङ्कारदीप्त्यम् धनतमुज्जता मनम् रामचन्द्रम् शतकोटिप्रविस्तरम् एकैकाक्षरम् पुंसा महापातकनाशनम् ध्यात्वा नीलोत्पलच्छामम् रामम् राजीवलोचनम् जानकीवल्लभम् एकम् जटामृतवन्दितम् सासीतूलधनुर्बाणम् नासी मुक्तम् परान्तकम् स्वलीलया जगत्क्रातु ृशक्तातु विश्वमित्रप्रियश्रुति प्राणम् पातु मखत्राता त्वम् सौमित्रिवत्सला जिह्नानिध्यानिधिः पातु स्कन्दो भोगमण्डिता सन्दो दिव्यायुधिः पातु भुजो भग्नेश कार्वता करोदिता पतिः पातु जग्विदित् दम् पातु खरध्वंसि नाभिज्ञानवदाशया सुग्रीवेश पतिः पातु सुतैतिमः पातु कुलमहंसिः सावैति सैते पातु सर्वे सन्तुकान्तका पातु रुमिति शमश्रीध पातु रामो सनुग्रहम् ीपुत्री विजयी विजयी भवे रामभद्रेति रामचन्द्रेति मासुरे च विन्दति जगज्जयतेन यन्त्रेण राम नाम्नाभिरक्षितम् यत्तम् तेन मानेतस्य सकलापदाम् अभिरामस्ति लोकानाम् रामस्यभूतसम्पन्नो सुकुमारो महाबलो विजलीकविशालाक्षो क्षीरविश्रान्तिनाम्बरो तृमूलाशिनो दान्तो तापसो ब्रह्मचारिणो सुतोदेशैको हन्तारो प्राये कार्णो रघुत्तमम् आपदर्शकनिशाक्षस्पुषा वक्षणा तत्कवची फणिभि चाप बाणो धरो युवा लक्ष्मणायनि कापुस्तम् पुरुषः पूर्णो कौसल्येयो रघुत्तमः पुराण पुरुषोत्तमा जानकी वल्लभ श्रीमा अप्रमेय पराक्रमा
इत्येतानि जपे नित्यम् मद्भक्तम् श्रद्धयान्विता अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशया नामम् दुर्वादनः श्यामम् कर्माक्षम् पीतवासरम् स्वन्ति नाम दुर्दिव्यै भते संसारिणो नरा कामम् नशन्तम् सुहृदम् मर्दनम् तापतिम् सुन्दरम् काकुस्थम् पुरुषानिधिम् पुण्यम् यत्प्रियम् धार्मिकम् राजेन्द्रम् सत्यसङ्गम् श्यामलम् शान्तमूर्तिम् लोकाभिरामम् कुन्तलयोगम् शान्तम् रामनारीम् रामाय रामभद्राय रामचन्द्राय एतसि रघुनाथाय नाथाय सीताया हृदये नमः राम राम रघुनन्दन राम राम श्रीराम राम सरत श्रीराम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम जनकम् नम राम राम श्रीराम राम चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ सर्वां प्रपद्ये रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र नैनं जने रामचन्द्र दयालु नैनं जाने नैव जाने न जाने पक्षिणे लक्ष्मणो यस्य रामे तु जनकात्मजा कृतो रामकेयस्य नन्दनम् अभिरामम् रणरङ्गधीरम् आजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरम् तम् श्रीरामदूतम् शरणम् प्रपद्ये मारुतितुल्येगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूतमुख्यम् श्रीरामदूतम् शरणम् प्रपद्ये सन्तम् राम रामेति अन्तम् मधुराक्षरम् कारुण्यकृपा शाखा वन्दे वाल्मीकि कोकिलम् आपदामतहर्तारम् दातारम् सर्वसम्पदा लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् अञ्जनम् नमदूतानाम् अर्जनम् नमदूतानाम् राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामम् रमेशम् भजे रामे चित्मीयता चिराचरचमु रामाय तस्मै नमः रामोऽभिनोति परायणम् परतरम् रामः सदाशोऽस्म्यहम् रामे चित्तलौ सदा भवतु मे भो राम मामुद्धरम् राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम भराणमे श्रीरामसिक ऋषि श्रीरामशस्त्रास्तोत्रम् सम्पूर्णम् श्री श्री रामचन्द्राय नमः।